नमस्कारः मित्राणि। अस्माकं कर्नाटकराज्ये वयं प्रतिदिनं भोजने ओदनं क्वथितं च खादामः। अतः प्रतिदिनं क्वथितं पक्तुं क्वथितचूर्णम् आवश्यकं भवति। ह्यस्तनदिने अहं क्वथितचूर्णं कृतवती अस्मि। अत्र अहं 250 ग्रां मितं धानकबीजानि स्वीकृतवती अस्मि। 125 ग्रां मितं चणकान्, 70 ग्रां मितं माषान्, 35 ग्रां मितं मेथिकाः, 30 ग्रां मितं जीरकान्, 10 ग्रां मितं सर्षपान्, दारुचिनी, मरीचि, लवङ्गम् आहत्य 20 ग्रां मितं, कानिचन कृष्णनिम्बपत्राणि, 800 ग्रां मितं रक्तमरीचान् च स्वीकृत्य सर्वान् विना तैलेन भर्जितवती अस्मि। 2 चमसमितं हरिद्राचूर्णं, हिङ्गुः अपि स्वीकृतवती अस्मि। सर्वान् पदार्थान् मिश्रके चूर्णितवती अस्मि। अत्र पश्यन्तु, क्वथितचूर्णं सिद्धमस्ति।